नमो नारायणाय। नमो नारायणाय। नमो नारायणाय। श्रीमन्नारायण कवचम। राजोवाच यया गुप्तः सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या बुभुजे श्रियम्। भगवन् तन्ममाख्याहि वर्म नारायणात्मकम्। यथा तथागिनः शत्रून् येन गुप्तो जयन्मृधे। श्रीशुक उवाच ऋतः पुरोहितस्त्वाष्ट्रो महेन्द्रायानुपृच्छते। नारायणाख्यं वर्माः तदिहैकमनाः शृणु। विश्वरूप उवाच दौताङ्घ्रिपाणिराचम्य स पवित्र उदङ्मुखः। कृतस्वाङ्गकरन्यासो मन्त्राभ्यां वाग्यतः शुचिः। नारायणमयं वर्म सन्नहेद्भय आगते। दैवभूतात्मकर्मभ्यो नारायणमयः पुमान्। पादयोर्जानुनोरूर्वोः उदरे हृद्यथोरसि। मुखे शिरस्यानुपूर्व्यादोङ्कारादीनि विन्यसेत्। ॐ नमो नारायणायेति विपर्ययमथापि वा करन्यासं ततः कुर्याद्वादशाक्षरविद्यया। प्रणवादियकारान्तमङ्गुल्यङ्गुष्टपर्वसु न्यसेद्धृदय ओङ्कारं विकारमनुमूर्धनि। षकारन्तु भ्रुवोर्मध्ये नकारं शिखया दिशेत्। वेकारं नेत्रयोर्युञ्ज्यात् नकारं सर्वसन्धिषु। मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः। सविसर्गं फणन्तं तत् सर्वदिक्षु विनिर्दिशेत्। ॐ विष्णवे नमः। इत्यात्मानं परं ध्यायेत्। ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपोमूर्तिम् इमं मन्त्रमुदाहरेत्। ॐ हरिर्विदध्यान् मम सर्वरक्षां न्यस्ताङ्घ्रिपद्मः पतगेन्द्रपृष्ठे। दरारिचर्मासि गदेषु चाप पाशां दधानोऽष्टगुणोऽष्टबाहुः। जले तु मां रक्षतु मत्स्यमूर्तिर्यादो गणेभ्यो वरुणस्य पाशात्। स्थलेषु मायावटुवामनो व्यात्। त्रिविक्रमः खेवतु विश्वरूपः। दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायान् नृसिंहोऽसुरयूथपारिः। विमुञ्चतो यस्य महाट्टहासं दिशो विनेदुर्न्यपतं च गर्भाः। रक्षत्वसौ माध्वनियज्ञकल्पः स्वदंष्ट्रयोन्नीतधरो वराघः। रामोद्रिकूटेष्वत विप्रवासे स लक्ष्मणो व्यात् भरताग्रजोऽस्मान्। मामुग्रधर्मादखिलात् प्रमादात् नारायणः पातु नरश्च हासात्। दत्तस्त्वयोगादथ योगनाथः पायाद्गुणेशः कपिलः कर्मबन्धात्। सनत्कुमारोऽवतु कामदेवात् हयशीर्षा मां पथि देवहेळनात्। देवर्षिवर्यः पुरुषार्चनान्तरात् कूर्मो हरिर्मां निरयादशेषात्। धन्वन्तरिर्भगवान् पात्वपथ्यात्। द्वन्द्वाद्भयाद् वृषभो निर्जितात्मा यज्ञश्च लोकादवताज्जनान्तात्। बलो गणात् क्रोधवशादहीन्द्रः द्वैपायनो भगवानप्रबोधात्। बुद्धश्च पाखण्डगणात् प्रमादात्। कल्किः कलेः कालमलात् प्रपातु। धर्मावनायोरुकृतावतारः मां केशवो गदया प्रातरव्यात्।
गोविन्द आसङ्गव मात्तवेणुः नारायणः प्राण उदात्तशक्तिः मध्यं दिने विष्णुररीन्द्रपाणिः देवो पराह्ने मधुहोग्रधन्वा सायं त्रिधामावतु माधवो मां दोषे वृषीकेश उतार्धरात्रे निशीथयेकोवतु पद्मनाभः श्रीवत्सधामा पररात्र ईशः प्रत्यूष ईशोऽसिधरो जनार्दनः दामोदरो व्याधनुसन्ध्यं प्रपाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगान्तानल तिग्मनेमि भ्रमत्समन्ताद् भगवत् प्रयुक्तं दन्दग्धि सैन्यमासु कक्षं यथा वातसखो हुताशः गदेशनि स्पर्शन विस्फुलिङ्गे निष्पिण्ड्यजित प्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहान् चूर्णय चूर्णयारीन् त्वं यातु दान प्रमथ प्रेतमातृ पिशाच विप्रग्रह घोर दृष्टीन् दरेन्द्र विद्रावय कृष्णपूरितो भीमस्वनोरेर्हृदयानि कम्पयन् त्वं तिग्मधारासि वरारि सैन्यम् ईश प्रयुक्तो मम छिन्दि छिन्दि चक्षुंषि चर्मन् शतचन्द्रचाधया द्विषामघोनां हरपापचक्षुषाम् यन्नो भयं ग्रहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्ट्रिभ्यो भूतेभ्योऽम्भोभ्य एव वा सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयान्तु संक्षयं सद्यो येन श्रेयः प्रतीपकाः गरुडो भगवान् स्तोत्र स्तोभश्छन्दो मयः प्रभुः रक्षत्वशेषकृच्छ्रेभ्यो विश्वक्सेनः स्वनामभिः सर्वापद्भ्यो हरेर्नाम रूपयानायुधानिनः बुद्धीन्द्रिय मनः प्राणान् पान्तु पार्षदभूषणाः यथाहि भगवानेव वस्तुतः सदसच्चयत् सत्येनानेन नः सर्वे यान्तु नाच मुपद्रवाः यथैकात्म्यानुभावानां विकल्परहितस्वयं भूषणायुधलिङ्गाख्य धत्ते शक्ति स्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपैर्नः सदा सर्वत्र सर्वगः विदिक्षु दिक्षूर्ध्व मदः समन्तात् अन्तर्बहिर्भगवान् नारसिंहः प्रहापयन् लोकभयं स्वनेन स्वतेजसाग्रस्तसमस्ततेजाः मघवन् इदमाख्यातं वर्म नारायणात्मकम् विजेष्यस्यञ्जसा येन दंशितोऽसुरयूथपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदा वा संस्पृशेत् सद्यः साध्वसात् स विमुच्यते न कुतश्चित् भयं तस्य विद्यां धारयतो भवेत् राजदस्युग्रहादिभ्यो व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कच्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गं जघौसमरुधन्वनि तस्योपरि विमानेन गन्धर्वपतिरेकदा ययौ चित्ररथः स्त्रीभिर्वृतो यत्र द्विजक्षयः गगनान्यपतत् सद्यः स विमानो ह्यवाक्शिराः सवालकिल्यवचनात् अस्तीन्यादाय विस्मितः प्रास्य प्राची सरस्वत्यां स्नात्वा धाम स्वमन्वगात् श्रीशुक उवाच य इदं शृणुयात् काले यो धारयति चाद्रुतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामधिगतो विश्वरूपाच्छतक्रतुः त्रैलोक्यलक्ष्मीं बुभुजे विनिर्जित्य मृधे सुरान्। ॐ नमो नारायणाय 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 ॐ नमो
ನಮೋ ನಾರಾಯಣಾಯ ಓಂ ನಮೋ ನಾರಾಯಣಾಯ ಓಂ ನಮೋ